वाल्मीकि रामायणं सुंदरकांडं सर्गं 16 वर्स 1-15 प्रशस्य तु प्रशस्तौ व्यां सीतां तां हरिपुङ्गवः गुणाभिरामं रामं च पुनश्चिन्ता परो अभवत् समुहूर्तम् इव ध्यात्वा बाष्पपर्याकुरेक्षणः सीताम् आश्रित्य तेजस्वी हनुमान् विललापः मान्या गुरुविनीतस्य लक्ष्मणस्य गुरुप्रिया यदि सीता अपि दुःख आर्ता कालो हि दुरतिक्रमः रामस्य व्यवसाय ज्ञा लक्ष्मणस्य च धीमतः नान्त्यर्थं शुभ्यते देवी गङ्गाइव जलदागमे तुल्यशील वयोवृत्तां तुल्य अभिजन लक्षणा राघवो अर्हति वैदेही तं च इयमसितहि क्षणा तां दृष्ट्वा नवहेम आभां लोककान्ताम् इव श्रियम् जगाम मनसा रामं वचनं च इदमब्रवीत् अस्या हेतोर्विशाल अक्ष्या हतो वाली महाबलः रावण प्रतिमो वीर्ये कबन्धश्च निपातितः विरादच्च हतसंख्ये राक्षसो भीमविक्रमः वने रामेण विक्रम्य महाइन्द्रेण इव शम्भरः चतुर्दशसहस्राणि रक्षसां भीमकर्मणा निहतानि जनस्थाने शरैरग्निशिख उपमैः करच्च निहतसंख्ये त्रिशिरा च निपातितः दूषणश्च महातेजा रामेण विदितात्मना ऐश्वर्यं वानराणां च दुर्लभं वालिपालितम् अस्या निमित्ते सुग्रीव प्राप्तवान् लोकसत्कृतम् सागरच्च मया क्रान्त श्रीमानदनदीपतिः अस्या हेतोर्विशाल अक्ष्या पुरी च इयं निरीक्षिता यदि रामसमुद्रान्तं मेदिनीं परिवर्तयेत् अस्या कृते जगच्च अपि युक्तम् इति एव मे मतिः राज्यं वा त्रिषु लोकेषु सीता वा जनकात्मजा त्रैलोक्यं राज्यं सकलं सीतायान आप्नुयात् कदा इयं सा धर्मशीलस्य जनकस्य महात्मनः सुता मैथिलराजस्य सीता भर्तु दृढव्रता वाल्मीकि रामायणं सुंदरकांडं चैप्टर 16 ए ब्रीफ समरी ऑफ वर्स 1-15 हनुमान इज ग्रीफ स्ट्रिकन सीइंग द प्लाइट ऑफ सीता दिस ब्रॉट टीयर्स टू हिज आईज एंड ही क्राइड अबाउट सीता एंड हिज आईज वेर टॉर्मेंटेड विथ टीयर्स देन ही felt to himself, knowing the effort of Sri Rama and gracious Lakshmana, Sita is not worried a lot like Ganga in the rainy season. He saw that Sita with the radiance of new gold like the goddess of Lakshmi, and he went by heart to Sri Rama
and spoke these words also to himself. For the sake of this Sita, the wide-eyed one, Vali of great strength has been killed. Kabanda, also equaling Ravana in strength, has been felled. Then at Janasthana, 14,000 of Rakshasas of terrible deed have been killed by arrows, equaling tongues of fires. By Rama with a famed mind, Kara and Dushana has been killed. For her sake, Sugriva obtained wealth of Vanaras ruled by Vali, difficult to be obtained and worshipped by the world. For her sake, with wide eyes, the ocean, lord of rivers and streams, has been crossed by me, and the city of Lanka has been explored. Then Hanuman felt, if she is that Sita, the daughter of King Janaka of Mithila, the great soul, a noble one with a firm resolution towards her husband. These were the thoughts going on in the mind of Vanaravira Hanuman on seeing Sita in Ashokavana. Shri Ramajayam, Shri Ramajayam, Shri Gurubhyo Namaha.